वयमुच्यता गोब्राह्मणेभ्यः शुभं भवतु राज्यं प्रजानं शान्तिर्भवतु गोत्रये मुद्गर्शोत्रशमांसमागन्तदेव सर्वाहं पूर्वसङ्गलितमानसिकवरदातिबुद्धिपूजा व्यवसायादि सुनिष्ठार्थे महालक्ष्मीपूजा होमक्रमारम्भे कृते इत्यादि तथा सर्वे नवग्रह एकादशस्था फलदं शुभं भवतु स्वानिर्भवतु शुभयां भवतु। ଧର କାଠ ଖଣ୍ଡ ମୁଁ ଘିଅ ଦେବି। ओं श्री सत्ये लक्ष्मी सपत्नापहोरात्रे पार्श्वे नक्षत्राणि रूपं वसनव्यातिमिष्टन महिषाणां महिषाणा सर्वलोकं महिषाणा महालक्ष्मी देवी स्वाहा। इदं मा महालक्ष्मी देवी। ओं श्री सत्ये लक्ष्मी सपत्नापहोरात्रे पार्श्वे नक्षत्राणि रूपं वसनव्यातिमिष्टन महिषाणां महिषाणा सर्वलोकं महिषाणा महालक्ष्मी देवी स्वाहा। इदं मा महालक्ष्मी देवी। श्री सत्यलक्ष्मी सपत्नापहोरात्रे पार्श्वे नक्षत्राणि रूपं वसनव्यातिमिष्टन महिषाणां महिषाणा सर्वलोकं महिषाणा महालक्ष्मी देवी स्वाहा। इदं मा महालक्ष्मी देवी। श्री शतलक्ष्मी सपत्नापहोरात्रे पार्श्वे नक्षत्राणि रूपं वसनव्यातिमिष्टन महिषाणां महिषाणा सर्वलोकं महिषाणा महालक्ष्मी देवी स्वाहा। इदं मा महालक्ष्मी देवी। ओं श्री सत्य लक्ष्मी सपत्नापहोरात्रे पार्श्वे नक्षत्राणि रूपं वसनव्यातिमिष्टन महिषाणां महिषाणा सर्वलोकं महिषाणा महालक्ष्मी देवी स्वाहा। इदं मा महालक्ष्मी देवी। ओं तद्विष्णु परमं पदं सदा पश्यन्ति सुरहरिविवहचक्षुराकतङ्ग्रे कृष्णाय नमो भगवते वासुदेवाय स्वाहा। इदं नमो भगवते वासुदेवाय। हरे कृष्णाय गोविद्य हरे कृष्णाय गोविन्दाय गोविन्दवल्लभाय जगन्नाथ बलभद्र सुभद्रादेवी स्वाहा। इदं जगन्नाथ बलभद्र सुभद्रादेवी। हरे कृष्णाय गोविन्दाय गोविन्दवल्लभाय राधामाधवाय मदनगोपालाय स्वाहा। इदं मदनगोपालाय। हरे कृष्णाय गोविन्दाय गोपीजनवल्लभाय नमो षाडग्रामशिलाचक्राय स्वाहा। इदं षाडग्रामशिलाचक्राय हे भविष्यत गोविन्द वासुदेव जगत्पते देहि मे तनं कृष्णं त्वामहं शरणागतः बालगोपालाय स्वाहा। इदं बालगोपालाय। ओं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पूर्वारुकमन्धनात्रमुख्यमृतात्रमशिवाय दडेश्वराय महारुद्राय स्वाहा। दडेश्वराय महारुद्राय। ओं त्र्यम्बकं ददामहे सुगन्धिं पुष्टिवर्धनं उर्वारुक बन्धनात्रमुख्यमृतात्मबुद्धीश्वराय सिद्धीश्वराय मुक्तीश्वराय बुद्धीश्वराय खिलाडेश्वराय स्वाहा। एकादश महारुद्राय जोगे जोगे तपस्तरंग वाज वाज वामहि सखान्द्रमूर्ति गौरी शङ्कराभ्यं स्वाहा। इदं गौरी शङ्कराभ्यं उग्रं वीरं महाविष्णु ज्वलन्तं सर्वतोमुखं नृसिंहभीषणं भद्र मृतावृतमां लक्ष्मीनारायणाय स्वाहा। इदं लक्ष्मीनारायणाय। ओं क्लीं हनुमानाय विद्महे परं ब्रह्माय धीमहि तन्न ब्रह्मं प्रचोदयात्। ओं हनुमानाय स्वाहा। इदं हनुमानाय। ओं आकृष्टेन ओजसा वर्तमान निवेशयनमृतमर्त्यं च हिरण्येन सवितारथेन देवजाति भुवनाकृष्णादित्य सूर्यनारायणाय रविनारायणाय स्वाहा। इदं रविमहाग्रहाय। ओं शनीश्वराय विद्महे सूर्यपुत्रा धीमहि तन्न सूर्य प्रचोदयात्। ओं शनीश्वर महाग्रहाय स्वाहा। इदं शनीश्वर महाग्रहाय। कर्णात् कर्णात् प्ररोहन्ति पुरुष पुरुषस्फुरितानि गर्भी प्रकटन शास्त्रेणं सतेने चङ्राहु महाग्रहाय स्वाहा। इदं राहु महाग्रहाय। केतुवृतावनकेतविणमर्ज्यापि सस्यभीर्जायथं केतु महाग्रहाय स्वाहा। इदं केतु महाग्रहाय। ओं वसन्तेनो ऋतुमदेवावसुस्त्रीवृताहृतः वसन्तादि षडर्तिभ्यो स्वाहा। इदं वसन्तादि षडर्तिभ्यो अनन्तवासु चैव चक्षुकर्कोटक तथा शङ्खगुडिकपद्मस्य महापद्मनमतरन्तादि अष्टकुल नागनागपत्नीभ्यो स्वाहा। इदं अनन्तादि अष्टकुल नागनागपत्नीभ्यो। ओं गौरी पद्मा शचीमेधा सावित्री विजया जया देवसेना स्वाहा स्वधा मातृलोक मातृदृष्टिखमातृष्ट्यात गुर्ज्यादि अष्टादश मातृगणिभ्यो स्वाहा। इति गुर्ज्यादि अष्टादश मातृगणिभ्यो। ओं भूर्भुवः स्वतः सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सावित्रीदेवी स्वाहा। इदं मा सावित्रीदेवी। ओं त्रतारमिन्द्रं हवे हवे स्वभावं शूरमिन्द्रं हयमि शक्रं पुरहितेन्द्राय स्वाहा। इदं इन्द्राय। ओं तन्नग्ने वरुणस्य बिन्द्वान्दविश्वहेडमया शिष्टाजिष्टवह्निविश्वादि शङ्कुशिप्रमुधमग्रहि स्वाहा। इदम् अग्रहि। ओं अम्यमाणिकेन स्वाहा। इदं मा विरजादेवी। ओं ऋग्वेदाय स्वाहा। इदं ऋग्वेदाय। ओं चतुर्वेदाय स्वाहा। इदं चतुर्वेदाय। ओं संवेदाय स्वाहा। इदं संवेदाय। ओं अथर्वेदाय स्वाहा। इदं अथर्वेदाय। सर्वादेवीभ्यो स्वाहा इदं सर्वादेवीभ्यो सर्वदेवताभ्यो स्वाहा इदं सर्वदेवताभ्यो सर्वदेवादेवी स्वाहा इदं सर्वदेवादेवी हमे सन्तुष्टावरुं शान्तिवृच्छत त्वं ब्रह्मातुं विष्णुनाथाय योगिनिरुपो नमस्तुति पिङ्गलसंसर्गस्याढ्यं पिङ्गलच्छान्तिरन्तरिक्षं शान्तिराप शान्तिरसोदयः शान्तिर्वनस्पति विश्वदेवाः शान्तिब्रह्म शान्तिरेव सन्तुष्टावरुं शान्ति प्रयच्छतः जाकुन्दिन्दुसारः भ्रमण।